नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। इदानीं वयं मेघदूतस्य अष्टमभागस्य अथवा अष्टमश्लोकस्य विषये आलोचनां कुर्मः। त्वामारूढं पवनपदवीमुद्गृहीतालकान्ताः प्रेक्षिष्यन्ते पथिकवनिताः प्रत्ययादाश्वसत्य कः सन्नद्धे विरहविधुरां त्वयुपेक्ष्येत जायां न स्यादन्योऽप्यहमिव जभो यः पराधीनवृत्तिः इति। नंबर 1 पवन पदवी इत्यस्यार्थः कः? आकाशः अथवा वायुमार्गः। नंबर 2 पथिकवनिता का प्रोषित भर्तृका। नंबर 3 प्रत्यय शब्दस्यार्थः कः? विश्वासः। नंबर 4 प्रेक्षिष्यन्ते अस्यार्थः कः? उत्कण्ठातिशयेन विलोकयिष्यन्ति। नंबर 5 सन्नद्धे अत्र विभक्तिः का भावे सप्तमी विभक्तिः। नंबर 6 सन्नद्धे इत्यस्यार्थः कः? व्यापृते अथवा बद्ध परिकरे। नंबर 7 पराधीन वृत्तिः कः? यख्यः अथवा अन्यायात जीवनः। नंबर 8 विरह विधुरा इत्यस्यार्थः कः? वियोगकृशा। नंबर 9 विधुरा इत्युक्ते किं? कृशा। नंबर 10 जाया का पत्नी। नंबर 11 उपेक्ष्येत इत्युक्ते किं? उपेक्षां कुर्यात्। नंबर 12 आकाशचारी कः? मेघः। नंबर 13 वल्लभः शब्दस्यार्थः कः? पतिः। नंबर 14 परवशः इत्यस्यार्थः कः? अन्यायतः अन्यायात्तः। परवशः इत्युक्ते अन्यायात्तः। नंबर 15 विधुरा इत्युक्ते किं? दुर्बला। नंबर 16 वनिता का स्त्री। नंबर 17 पथिक वनिता का पांथ स्त्री। नंबर 18 वृत्ति शब्दस्यार्थः कः? व्यापारः। नंबर 19 पवन पदवी का आकाशमार्गः। नंबर 20 पवन पदवी विग्रह वाक्यं कथं भवति? पवनस्य पदवी। नंबर 21 पवन पदवी इत्यत्र समासः कः? षष्ठी तत्पुरुष समासः। नंबर 22 पथिकः इत्यत्र केन सूत्रेण कन् प्रत्ययः भवति।
पथस्कन् इत्यनेन सूत्रेण। नंबर 23 पथिकाः इत्यत्र कः प्रत्ययः भवति? कन् प्रत्ययः भवति। नंबर 25 पथस्कन् इत्यत्र केन सूत्रेण शकारस्य लोपः जातः? स प्रत्ययस्य इत्यनेन सूत्रेण। अनन्तरं पथिकाः विग्रहवाक्यं कथं भवति? पन्थानं गच्छन्ति इति। नंबर 26 आश्वसत्य कथम अयं शब्दः साधुः भवति? आदि प्रभृतिभ्यः शपः अनेन शप् प्रत्ययस्य लुग् भवति। सप्स्यनोर्नित्यम् अनेन सूत्रेण आश्वसत्य इति रूपं सिद्ध्यति। मल्लिनाथः भ्यादिगणे पाठस्य कल्पनां कृत्वा आश्वसत्य इति साधयति। नंबर 27 अलकान्ता विग्रहवाक्यं कथं भवति? अलकानाम् अन्ताः। नंबर 28 अलकान्ता अत्र समासः कः? षष्ठी तत्पुरुष समासः। नंबर 29 प्रेक्षिष्यन्ते इत्यत्र उपसर्गं निर्दिशत प्र उपसर्गः। नंबर 30 प्रेक्षिष्यन्ते अत्र धातुः कः? ईक्ष्य अवलोकने। नंबर 31 प्रेक्षिष्यन्ते कस्मिन् लकारे अस्ति? लृट् लकारे अस्ति। नंबर 32 सन्नद्धे अत्र उपसर्गः कः? सम् उपसर्गः। नंबर 33 सन्नद्धे अत्र धातुः कः? नः धातुः। नंबर 34 सन्नद्धे अत्र प्रत्ययः कः? क्त प्रत्ययः। नंबर 35 सन्नद्धे इत्यत्र कीदृशी सप्तमी विद्यते? भावे सप्तमी। नंबर 36 पराधीना वृत्तिः विग्रहवाक्यं कथं भवति? पराधीना वृत्तिः यस्य सः। नंबर 37 पराधीना वृत्तिः अत्र समासः कः? बहुव्रीहि समासः। नंबर 38 विधुरा अत्र विग्रहवाक्यं कथं भवति? विगता धूः भारः यस्याः सा। नंबर 39 विधुरा अत्र समासः कः? बहुव्रीहि समासः। नंबर 40 विरह विधुरा अत्र विग्रहवाक्यं किं? विरहेण विधुरा इति। नंबर 41 विरह विधुरा अत्र समासः कः? तृतीया तत्पुरुष समासः। नंबर 42
विधुरा इत्यत्र कः प्रत्ययः भवति? अप्रत्ययः भवति। नंबर 43 विधुरा इत्यत्र केन सूत्रेण अप्रत्ययः भवति? ऋक्पुरद्धुपथामानख्ये अनेन सूत्रेण अप्रत्ययः भवति। नंबर 44 विरह विधुरा कस्याः विशेषणं भवति? जायायाः। नंबर 45 जाया शब्दस्य विग्रहवाक्यं किम? जायते अस्याम इति जाया। नंबर 46 जाया इत्यत्र प्रत्ययः कः? यक् प्रत्ययः। नंबर 47 जाया इत्यत्र धातु कः? जनीर प्रादुर्भावे धातुः। नंबर 48 जाया इत्यत्र केन सूत्रेण यक् प्रत्ययः भवति? जनेर यक् इत्यनेन सूत्रेण। नंबर 49 जाया इत्यत्र केन सूत्रेण टाप् प्रत्ययः भवति? अजाद्यतस्टाप् अनेन सूत्रेण। नंबर 50 जाया विषये मनुः मनुस्मृतौ किं वदति? पतिर्भार्या संप्रविश्य गर्भो भूत्वेह जायते। जायायास्तद्धि जायात्वं यदस्यां जायते पुनः। इत्युक्ते मनुः कथयति पतिर्भार्या संप्रविश्य गर्भो भूत्वेह जायते। जायायास्तद्धि जायात्वं यदस्यां जायते पुनः। नंबर 51 जनोः यः पराधीनवृत्तिः अत्र अलंकारः कः? अर्थान्तरन्यासालंकारः। नंबर 52 अस्मिन् श्लोके वृत्तं किम्? मंदाक्रांतावृत्तम्। नंबर 53 कीदृशः पुरुषः स्वपत्नीमुपेक्ष्यते? पराधीन पुरुषः। नंबर 54 कः सन्नद्धे विरह विधुरा इत्यत्र कर्तृपदं किं? कः? नंबर 55 अलका शब्दस्यार्थः कः? चूर्णकुंतला अथवा अलका नगरी। नंबर 56 पदवी शब्दस्यार्थः कः? मार्गः। नंबर 57 पवन पदवी इत्यस्यार्थः कः? वायुमार्गः अथवा आकाशमार्गः। नंबर 58 आरूढ़मित्युक्ते किं? प्राप्तम्। नंबर 59 आश्वसत्य इत्युक्ते किं? विश्वसिताः। नंबर 60 प्रेक्षिष्यन्ते इत्युक्ते किं? अत्युत्कण्ठया विलोकयिष्यन्ति। नंबर 61 कः इत्युक्ते कः? कतवः।
नंबर 62 कस्मिन् जने विश्वासं नैव कुर्यादिति महाभारतं कथयति अविश्वस्ते जने। नंबर 63 विश्वस्ते कीदृशाः विश्वासाः नैव कर्तव्याः इति महाभारतं वदति अति विश्वासाः यथा महाभारते न विश्वसेदविश्वस्ते विश्वस्ते नाति विश्वसेत्। भट्टिकाव्ये विश्वस्त विषये किं उक्तम्? आश्वसेयुर्निशाचराः। नंबर 65 आश्वसत्य इत्यस्य कः पाठभेदः सिद्धांत कौमुद्यां वर्तते? आश्वसन्त्यः। नंबर 66 उद्गृहीतालकान्ताः इत्यत्र विग्रहवाक्यं कथं भवति? उद्गृहीता अलकान्ता याभिस्ताः। नंबर 67 उद्गृहीतालकान्ता अत्र समासः कः? बहुव्रीहि समासः। नंबर 68 वृत्तिः इत्यत्र प्रत्ययः कः? तिन् प्रत्ययः। नंबर 69 वृत्तिः इत्यत्र कस्मिन् अर्थे तिन् प्रत्ययो भवति? भावार्थे। नंबर 17 पराधीना अत्र विग्रहवाक्यं कथं भवति? परस्य अधीना। नंबर 71 पराधीना वृत्तिः विग्रहवाक्यं कथं भवति? पराधीना वृत्तिः यस्य सः। नंबर 72 पराधीना वृत्तिः अत्र समासः कः? बहुव्रीहि समासः। नंबर 73 स्यात् अत्र लकारः कस्मिन् अर्थे प्रयुज्यते? स्यात् अत्र लकारः कः? स्यात् इत्यत्र लकारः कः? कस्मिन् अर्थे प्रयुज्यते? असभुवि इति धातु विधिलिंग लकारः संभावनार्थे प्रयुज्यते। नंबर 74 विरह विधुरा नाम विरह विधुरां कस्याः विशेषणं भवति? जायामित्यस्याः। नंबर 75 जनेर्यक् कीदृशम् इदं सूत्रं भवति? औणादिक सूत्रं भवति। नंबर 76 उपेक्षेत अत्र लकारः कः? विधिलिंग लकारः। नंबर 77 नस्वादन्या अहमिव जनो यः पराधीन वृत्तिः अत्र अलंकारः कः? अर्थान्तरन्यासालंकारः। नंबर 78 अर्थान्तरन्यासालंकारः कस्मात् कारणात् अत्र श्लोके भवति? सामान्येन विशेषस्य समर्थन कारणात्। एतावत् पर्यन्तं मेघदूतस्य अष्टम भागस्य नाम अष्टम श्लोकस्य पाठः समाप्तः जातः। पुनः श्वः नवम भागस्य नवम श्लोकस्य पाठः आरप्स्यते।
तस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।